शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ध्यानं श्रीमन्मातरमम्बिकां विधिमनोजातां सदाभीष्टदां स्कन्देष्टां च जगत्प्रसूं विजयदां सत्पुत्रसौभाग्यदां सद्रत्नाभरणान्वितां सकरुणां शुभ्रां शुभां सुप्रभां षष्ठां स्यां प्रकृतेर्परं भगवतीं श्रीदेवसेनां भजे। षष्ठां स्यां प्रकृतेर्शुद्धां सुप्रतिष्ठां च सुव्रतां सुपुत्रदां च सुभदां दयारूपां जगत्प्रसूं श्वेतचम्पकवर्णाभां रक्तभूषणभूषितां पवित्ररूपां परमं देवसेना परां भजे। स्तोत्रम्। नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः। शुभायै देवसेनायै षष्ठी देव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठी देव्यै नमो नमः। सृष्ट्यै षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठी देव्यै नमो नमः। सारायै शारदायै च परादेव्यै नमो नमः। बालाधिष्ठातृदेव्यै च षष्ठी देव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदायै च कर्मणां प्रत्यक्षायै सर्वभक्तानां षष्ठी देव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठी देव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधवर्जितायै षष्ठी देव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी मानं देहि जयं देहि द्विषो जहि महेश्वरि धर्मं देहि यशो देहि षष्ठी देवी नमो नमः। देहि भूमिं प्रजां देहि विद्यां देहि सुपूजिते कल्याणं च जयं देहि षष्ठी देव्यै नमो नमः। इति देवीं च संस्तुत्य लभेत् पुत्रं प्रियव्रतं यशस्विनं च राजेन्द्रं षष्ठी देवी प्रसादतः। षष्ठी स्तोत्रम् इदं ब्रह्मान् यः शृणोति तु वत्सरम् अपुत्रो लभते पुत्रं वरं सुचिरजीवनम्। वर्षमेकं च या भक्त्या संस्तुत्येदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्ध्या प्रसूयते। वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं शुचिरायुष्यवन्तं च सूते देवी प्रसादतः। काकवन्ध्या च या नारी मृतवत्सा च या भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठी देवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति चेत् मासेन मुच्यते रोगान् षष्ठी देवी प्रसादतः। जय देवी जगन्मातः जगदानन्दकारिणी प्रसीद मम कल्याणि नमस्ते षष्ठी देवते। इति श्री षष्ठी देवी स्तोत्रम् सम्पूर्णम्।